अथा अङ्गालेपस्थलम् दिक्कालाद्यनवच्छिन्नम् दिक्कालाद्यनवच्छिन्नम् चिदानन्दमयं महत् चिदानन्दमयं महत् यस्य रूपमिदं ख्यातम् यस्य रूपमिदं ख्यातं सोङ्गाले पि होच्यते सोङ्गाले पिहोच्यते समस्त जगदात्मापि समस्त जगदात्मापि संविद्रोपो महामतिः संविद्रोपो महामतिः लिप्यते नैव संसारैः लिप्यते नैव संसारैः यथा धूमाधिभिर्नभः यथा धूम

न विकल्पो न वासना न विकल्पो न वासना केवलं चित्स्वरूपस्य केवलं चित्स्वरूपस्य गलितप्राकृतात्मनः गलितप्राकृतात्मनः घटादिषु पृथग्भूतम् घटादिषु पृथग् ब्रूतम् यथाकाशम् न भिद्यते यथाकाशम् न भिद्यते तथोपाधिगतम् ब्रह्मा तथोपाधिगतम् ब्रह्मा नानारूपम् न भिद्यते नानारूपम् न भिद्यते अनश्वरम निर्देश्यम् अनश्वरम निर्देश्यम् यथा व्योम प्रकाशते यथा व्योम प्रकाशते तथा ब्रह्मापि चैतन्यम् तथा ब्रह्मापि चैतन्यम् अत्र वैशेषिकी कला अत्र वैशेष कला न देवत्वं न मानुष्यं न देवत्वं न मानुष्यं न तिर्यक्त्वं न चान्यथा न तिर्यक्त्वं न चान्यथा सर्वाकारत्वमाख्यातम् सर्वाकारत्वमाख्यातं जीवन्मुक् तस्य योगिनः जीवन्मुक्तस्य योगिनः इति अङ्गालेपस्थलम्